कूर्मः आचार्य। येन अक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चरणैर्गुणैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरा। राजसूय सूर्य मृषोद्य रुच्य कुप्य कृष्टपच्याव्यथ्याः अस्माकं सूत्रमनुवर्तते। राजसूय सूर्य मृषोद्य रुच्य कुप्य कृष्टपच्य अव्यथ्याः इति सूत्रम् अनुवर्तते। तत्र वयं ह्यः राजसूय इति पदस्य व्युत्पत्तिं दृष्टवन्तः। तदनन्तरं पुनः सूर्य इति शब्दस्यापि व्युत्पत्तिं दृष्टवन्तः। तदनन्तरम् इदानीम् अग्रिमः शब्दः अस्ति अत्र मृषोद्य इति शब्दः। मृषोद्य इति शब्दः तस्मिन् विषये सिद्धान्तकौमुद्याम् उक्तमस्ति। तत्र मृष उपपदात् वदेः कर्मणि नित्यं क्यप् इति निपात्यते। निपातनसूत्रमिदं तत्पूर्वमेव मया उक्तं। किं निपात्यते? मृष इति उपपदात् मृषा मिथ्या असत्यम् इत्यादि अर्थे मृषा शब्दः भवति। मृषा इति मिथ्या इत्यर्थः। मिथ्या असत्यं वा असत्यकथनम् इत्यादिकं मृषा इति वदति। तर्हि मृषा इति उपपदं तस्मात् वद् धातु कर्मणि किं भवति? क्यप् प्रत्ययः नित्यं भवति इति तत्र अत्र एकं वाक्यं केन उक्तं? सिद्धान्तकौमुदीकारेण उक्तमस्ति। अर्थात् नित्यं तत्र क्यप् विधीयते। विधीयते नाम निपात्यते अनेन सूत्रेण। एवं मृषोद्यम् इति शब्दः भवति। मृषोद्यम् इति शब्दस्य व्युत्पत्तिः ततः भवति। मृषा इति शब्दः, मृषा इति शब्दात् वद् धातु, वद् धातोः क्यप् प्रत्ययः, अनेन सूत्रेण क्यप् प्रत्ययः इति तत्र मृषोद्यमिति तत्र रूपं भवति। तत्र एवमस्ति, वयं पश्यामः। तत्र मूलधातुः तत्र अस्ति, वद् धातुः अस्ति। वद् धातु व्यक्तायां वाचि इति अस्ति। वद् धातु व्यक्तायां वाचि इति भुवादिगणे पठितधातुः एषः परस्मैपदी। सकर्मकः धातुः सेट् अस्ति। अनन्तरं यजादिगणेपि अस्ति। तर्हि भुवादिगणपठितधातुः अस्ति। तर्हि एवं वदति वदतः वदन्ति इति रूपं वयं जानीमः। तर्हि वयम् अत्र रूपं पश्यामः। अत्र अस्माकं हस्ते वयं पश्यामः, तत्र मृषा इति उपपदम् अस्ति। मृषा इति उपपदमस्ति। वद् धातु ततः यत् प्रत्यय क्यप् प्रत्ययः भवति। तत्र एवं भवति। मृषा इति तु अग्रे अनुवर्तते। मृषा अनन्तरं तत्र एवमस्ति, वयम् इतः पूर्वमपि तत्र सूत्रं दृष्टवन्तः। वचि स्वपि यजादीनां किति इति सूत्रं वयम् इतः पूर्वं दृष्टवन्तः। सम्प्रसारणविधायकं सूत्रं। सम्प्रसारणविधायकं सूत्रमेतत्। वचि स्वपि यजादीनां तत्र किं भवति? किति इति। यजादीनाम् इति यजादिगणः। यजादीनां तत्र पुनः वचि स्वपि यजादीनां किति इति सूत्रेण तत्र किं भवति? वकारस्य सम्प्रसारणं भवति। वकारस्य सम्प्रसारणं भवति चेत्
तत्र पश्यामः वकारस्य सम्प्रसारणं भवति तर्हि उकारः भवति तदनन्तरं तत्रत्य अकारः अपि अस्ति तदनन्तरं तत्र दकारः अपि तत्र अस्ति एवं भवति अनन्तरं पश्यतु व तत्र व इत्यस्य स्थाने उकारः तदनन्तरं पुनः वकारस्य स्थाने उकारः तदनन्तरम् अकारः तत्र अस्ति एव तदनन्तरं दकारः अनन्तरम् अस्माकं प्रत्ययः यकारः इदानीं वयं जानीमः यत्र सम्प्रसारणाच्च इति सूत्रेण पूर्वरूप एकादेशः भवति तत्र पूर्वरूप एकादेशः भवति चेत् मृषा अनन्तरम् उ अनन्तरं पूर्वरूपे एकादेशः इदानीम् एक एव वर्णः भवति तत्र दकारः अनन्तरं पुनः यकारः भवति इदानीं पश्यतु मृषा मृषा उद्य इति भवति मृषा अनन्तरम् उद्य मृषा उद्य इति रूपं भवति मृषा उद्य इति स्थिते तत्र पुनः गुणः भवति तत्र गुणः भूत्वा सम्प्रसारणं पूर्वरूपम् अनन्तरं गुणः भूत्वा मृषोद्य इति प्रातिपदिकं भवति मृषोद्य इति प्रातिपदिकं डिस्प्ले न दृश्यते किं भवति मृ तत्र शोद्य इति भवति तदनन्तरं सुप्रत्यये तत्र एवमस्ति एतस्मिन् विषये कश्चन नियमः अस्ति तद्वयं पश्यामः तत्र पश्यतु मृषो उपपदात् वदेः कर्मणि नित्यं क्यप् मृषोद्यम् इति नपुंसकलिङ्गं रूपं दत्तमस्ति अत्र नपुंसकलिङ्गं रूपं दत्तमस्ति इति कृत्वा तत्र सुप्रत्ययः तस्य अमादेशः अम इति आदेशः भवति अमादेशः भवति राइट अमादेशः भवति चेत् मृषोद्यम् इति रूपं भवति मृषोद्यम् इति रूपं भवति राइट एवमस्ति मृषोद्यम् इति रूपं भवति तर्हि एवं प्रक्रिया भवति एतस्य मृषोद्यम् इति मिथ्याकथनम् इत्यर्थे मिथ्या कथयति इत्थे मृषोद्यम् इति शब्दः भवति मृषोद्यम् इति तस्मिन् विषये वयं कौमुदी मध्ये पश्यामः तत्र एवमस्ति पश्यतु विशेषनिघ्नोऽयम् इति एकं वाक्यमस्ति अत्र विशेषनिघ्नोऽयम् इत्युक्ते अत्र विशेष अनुसारम् एतस्य शब्दस्य लिङ्गनिर्णयः भवति अर्थात् यदि विशेष्यं नपुंसकलिङ्गमस्ति तर्हि मृषोद्यम् इति नपुंसकलिङ्गे भवति यदि विशेष्यं पुल्लिङ्गे अस्ति मृषोद्यः इति रूपो भवति यदि न स्त्रीलिङ्गे अस्ति चेत् मृषोद्या इति भवति विशेष आधारेण एतस्य लिङ्गनिश्चयः भवति इति विशेषनिघ्नोऽयम् इति तत्र पश्यतु यदा अत्र नपुंसकलिङ्गे दर्शितं पुल्लिङ्गेपि अत्र दर्शयति पश्यतु उच्छ्राय सौन्दर्यगुणाः मृषोद्याः इति कस्मिंश्चित् काव्ये अस्ति एतद् वाक्यम् उच्छ्राय सौन्दर्य रेवतक पर्वतस्य वर्णनमस्ति कुत्रचित् तस्मिन् विषये एतदस्ति तत्र प्रतिपादयति तत्र वर्णन तत्र वस्तुतः पर्वतस्य औन्नत्यम् अनन्तरं सौन्दर्यगुणाः मृषोद्याः इति अर्थात् कविना तत्र असत्यम् उक्तम् इति तत्र एवम् अस्ति कश्चन किञ्चित् वाक्यमस्ति कुतश्चित् तत्र दत्तमस्ति तत्र परन्तु अस्माकं विषयः नाम तत्र उच्छ्राय सौन्दर्यगुणाः इति तत्र पुल्लिङ्गे तदनन्तरं तत्र मृषोद्याः इति तत्र तस्य विशेषणरूपेण तत्र विशेषं तत्र गुणाः मृषोद्याः इति भवति तत्र अर्थात् तस्य आशयः नाम विशेषनिघ्नः इति अर्थात् विशेषानुसारं तत्र लिङ्गं भवति तस्य इत्यर्थः अग्रे गच्छामः
अग्रिमः शब्दः अस्ति सूत्रे रुच्य इति शब्दः। रुच्य, रोचते इति रुच्यः इति अस्ति। रोचते इति रुच्यः, रोचते इति तत्र धातु भवति, रुच धातु भवति। रुच धातोः तत्र किं भवति, रुच इति धातु। रुच धातु, रुच दीप्तावभिप्रीतौ इति धातु अस्ति। पश्यतु भवन्तः, रुच धातु, रुच धातोः एवमस्ति, तत्र रूपं रुच दीप्तौ अभिप्रीतौ च इति। रुच धातु, रुच दीप्तौ अभिप्रीतौ च इति सूत्रा इति तत्र धातुपाठे भुवादिगणपठित धातुः। तत्र अनुदात्त इत्यस्ति, अनुदात्त रुच इति अस्ति अन्ते। तदा तद् वस्तुतः अस्माभिः दृष्ट्वा अवगन्तुं न शक्यते, तदनुभवेन भवति। रुच इति अस्ति, तत्र रुच इति वस्तुतः अन्तिम अकारः अनुदात्तः अस्ति। अनुदात्तः तत्र अन्तिम अकारः इत् भवति। इत् भवति इति कृत्वा तत्र किं भवति, रुच दीप्ताव अप्रीतौ अभिप्रीतौ इति भुवादिगण आत्मनेपदी भवति। अकर्मक धातु सेट् अस्ति। तत्र पश्यामः, रोचते रोचते रोचन्ते इति रूपं भवन्तः जानन्ति। रुच धातोः तत्र वस्तुतः प्रक्रिया बहु सरला अस्ति। तत्र विशेषतया किमपि करणीयं नास्ति अस्माभिः। रुच धातोः तत्र केप्पु प्रत्ययः भवति। रुच धातोः केप्पु प्रत्ययः, तर्हि किमपि नास्ति, तत्र रुच्य इति भवति, रूपं भवति। रुच्य इति प्रातिपदिकं भवति, रुच्यः इति। तस्मात् सुप्रत्यये ऋत्वे विसर्गे रुच्यः इति रूपं भवति। ऋत्वे विसर्गे रुच्यः इति रूपं भवति। रुच या रुच्य, रुच्यः इति रूपं भवति। अग्रिममस्ति तत् समाप्तम्। इदानीं रोचतेः इति रुच्यः। इदानीं कुप्य इति शब्दः भवति। कुप्य इति शब्दः तत्र एवमस्ति, अत्र निपातयति। कुपेः आदेः गुत्वं च संज्ञायां सुवर्णभिन्नं धनं कुप्यं गोप्यमन्यत् इति एतावत्पर्यन्तं तस्य विवरणम् अस्ति। तत्र मूलधातुः अस्ति गुप धातु। गुप धातोः तत्र केप्पु प्रत्ययः भवति। गुप धातु, गुप धातोः केप्पु प्रत्ययः भवति। गुप इति धातु पश्यतु। गुपुरक्षणे इति धातु अस्ति। गुपुरक्षणे इति धातु। तस्मात् गुपुरक्षणे गुपगोपने भिन्न भिन्न धातवः सन्ति। अत्र गुपुरक्षणे इति तत्र गुपुरक्षणे वा गुपगोपने वा भवति। गुपगोपनेपि तत्र भवितुमर्हति। पश्यतु। गुपगोपनेपि भवति। गुपगोपने इत्यर्थेपि तत्र एतद् रूपं भवितुमर्हति। किमपि वा तत्र द्रष्टुं शक्नुमः वा वयम्। एकं परस्मैपदी अस्ति, एकम् आत्मनेपदी अस्ति। तत्र तेन अधिकभेदः नास्ति। पश्यतु तत्र एवमस्ति। गुपधातु, गुपधातोः आचार्यः किं प्रतिपादयति इति पश्यतु। गुपेः आदेः कुत्वम् इति भवति। निपात्यते, एतत् सर्वं निपात्यते। अत्र कोऽपि सूत्रेण विधीयते इति नास्ति, निपात्यते। तत्र गुपरक्षणे इति धातु। तस्मात् तिङन्त तत्र गोपायति, गोपायतः, गोपायन्ति इति तत्र रूपं दर्शयति इति एकं रूपं। तद् अपरधातु अस्ति गुप, तदपि वयं पश्यामः एकवारं, तस्य किं रूपं भवति इति पश्यामः। तत्र एतदस्ति आत्मनेपदी अस्ति। तत्र एवं जुगुप्सते, जुगुप्सेते, जुगुप्सन्ते इति रूपं भवति तत्र गोपने निन्दायां च। परन्तु जनरली गुपधातु गोपनार्थे पूर्वोक्तधातुरेव प्रयुज्यते। तर्हि अत्र पश्यामः गुप धातु, तस्मात् केप्पु प्रत्ययः। गुपधातोः केप्पु प्रत्ययः। तत्र आचार्यः अपरस्य अपरम् एकं विषयमपि अत्र निपात्यते। गुपेः आदेः
कुत्वं च इति गुपधातोः तत्र प्रथमवर्णस्य गकारस्य स्थाने ककारः विधीयते गकारस्य स्थाने ककारः विधीयते तदेव तत्र ककारविधानेन तदेव कुत्वं च इति संज्ञार्थे संज्ञा इत्यर्थे कस्यचित् संज्ञा इत्यर्थे तर्हि किं भवति तत्र कुप इति भवति इदानीं पश्यतु कुप या इति एतदपि निपात्यते एतद् विशेषसूत्रं नास्ति निपात्यते तर्हि मिलित्वा किं रूपं भवति किं प्रातिपदिकं भवति कुप्य इति प्रातिपदिकं भवति तस्मात् प्रथम एकवचने सुप्रत्ययः तत्र अमादेशः पूर्वरूपे कुप्यम् इति रूपं भवति तर्हि कुप्यम् इत्युक्ते किमस्ति कुप्यम् इति कुत्रचित् विशेषार्थे कुप्यम् इति शब्दस्य प्रयोगः भवति सर्वत्र यत्किमपि गोपयति रक्षणं करोति तत्सर्वं कुप्यं नास्ति यत्किमपि गोपयति इति सर्वं कुप्यं नास्ति सुवर्णरजतभिन्नं धनं कुप्यं सुवर्णरजतभिन्नं धनं कुप्यम् अन्य सर्वं गोप्यम् इति प्रयोगः भवति पश्यतु सुवर्णरजतभिन्नं धनं यदि नाणकानि भवन्ति यदा तत्र एवं भिन्न भिन्न किमपि अन्यत् किमपि यत्किमपि धनं तत् सुवर्णरजतभिन्नं धनं कुप्यं गोप्यम् अन्यत् इति उक्तं तत्र गोप्यम् अन्यत् अर्थात् अन्य सर्वं यत्किमपि एवं गोपनीयं यत्किमपि अस्ति गोपयितुं योग्यं तत्सर्वं गोप्यम् इति शब्देन व्यवह्रियते सुवर्णरजतभिन्नं धनं यदस्ति तत् कुप्यम् इति उच्यते इति तत्र कश्चन प्रयोगः तर्हि एवं कुप्यम् इति शब्दः अनन्तरं गोप्यम् इति शब्दः भवति तर्हि अत्र कुप गुप यतद् केप्पु प्रत्ययः निपात्यते तदनन्तरं गुप धातोः तत्र यः गकारस्य स्थाने ककारः अपि निपात्यते कुत्वमपि निपात्यते अनेन सूत्रेण अत्र एवं विषयः अस्ति तर्हि गुप धातोः कुप्यम् इत्यपि रूपमस्ति गोप्यम् इत्यपि रूपमस्ति कुप्यम् इत्युक्ते सुवर्णरजतभिन्नं धनम् इत्यर्थः अन्य सर्वं गोप्यम् तत्र एवमस्ति अग्रिमः शब्दः अस्ति कृष्टपच्यः इति शब्दः कृष्टपच्यशब्दः कृष्टपच्य इति शब्दः कृष्टे स्वयमेव पच्यन्ते इति कृष्टपच्याः इति कर्मकर्तरि प्रयोगः भवन्तः जानन्ति कर्मणः महत्त्वम् इति अधिकं दर्शयितुं कर्मकर्तरि प्रयोगः इति प्रयोगः भवति यदा पच्यते ओदनः स्वयमेव इत्यादि प्रयोगाः भवन्ति तत्र यदा भवन्तः सिद्धान्तकौमुद्यां कर्मकर्तरि प्रयोगः इति तत्र एकं प्रकरणमेव अस्ति तद् भवन्तः एतस् निमित्तं द्रष्टुं शक्नुवन्ति यत्र कर्मणः महत्त्वं प्रतिभातयति कर्मणः तत्र किञ्चित् इतोपि किञ्चित् अधिकं महत्त्वं दर्शनीयम् इति अस्ति तादृशे सन्दर्भे कर्मकर्तरि प्रयोगः इति कश्चन प्रयोगः भवति तर्हि कर्मणः कर्तृत्वं तत्र भवति तर्हि एवमेव तदा यदा ओदनं पच्यते ओदनः स्वयमेव वस्तुतः ओदनमिति कर्म अस्ति तद् देवदत्तः ओदनं पचति इति तत्र ओदनमिति कश्चन पचति तर्हि ओदनमिति कर्म वस्तुतः परन्तु तत्र किं भवति पच्यते ओदनः स्वयमेव वयं वदामः खलु यदा कुत्रचित् तण्डुलानि अपि एवं भवन्ति तद् एवमस्ति तद् अल्पकालेन इव तस्य पाकः भवति तर्हि तदेव पच्यते ओदनः स्वयमेव इति प्रयोगः पच्यते ओदनः स्वयमेव इत्युक्ते यदा वयं महानसे केवलं किञ्चित् तण्डुलं कुत्रचित् स्थापयामः तत् स्वयमेव पच्यते इत्यर्थः नास्ति तस्य स्वयमेव पच्यते इत्यर्थः नास्ति तस्य अर्थः तस्य महत्त्वम् अर्थात् तस्य किञ्चित् इतोपि प्रशंसा अर्थात् तादृशं गुणयुक्तम् अस्ति इति वा तादृश अर्थे तस्य प्रयोगः भवति तत्र तेन स्वयमेव पच्यते इति पच्यन्ते इत्यादि प्रयोगाः भवन्ति तर्हि अत्र कृष्टपच्याः इत्युक्ते कृष्टे इत्युक्ते कृषिक्षेत्रः इत्यर्थः कृषिक्षेत्रम् इत्यर्थः तत्र यत्र कृष्टप्रदेशे कृष्टप्रदेशः अथवा यथा समयम् इत्यर्थे स्वयमेव पच्यन्ते इत्यर्थे कृष्टपच्याः इति प्रयोगः भवति कर्मकर्तरि प्रयोगः एषः कृष्टपच्याः इति तत्र एतेन सूत्रेण निपात्यते अन्यत्र नास्ति तस्मात् तत्र पश्यतु कर्मकर्तरि प्रयोगे अन्यत्र तु कुत्वं भवति यदा कृष्टपाक्यः इति भवति
अन्यत्र तु चचोः कुखिण्यतोः इति तत्र किं भवति पाक्य इति शब्दः भवति अत्र पाच्य पच्य इति शब्दः भवति कृष्टपच्यः इति कृष्टपच्याः कर्मकर्तरि कृष्टे स्वयमेव पच्यन्ते कृष्टप्रदेशे स्वयमेव पच्यन्ते इत्यर्थे कृष्टपच्याः इति शब्दः कृष्टपच्याः इति शब्दः तत्र वयं पश्यामः कथं भवति एतत् इति तत्र विशेषतया तत्रापि सरलता अस्ति पच् धातु वयम् इतः पूर्वं दृष्टवन्तः इति मन्ये डुपचषपागे इति भवति भवन्तः पश्यतु डुपचष्पागे इति अस्ति वयं पूर्वं दृष्टवन्तः एतत् एतं धातुं डुपचष् इति धातु पचति पचत एतत् दृष्टम् अस्माभिः पूर्वं तेन कारणेन अत्र अधिकविवरणस्य आवश्यकता नास्ति तत्र कृष्ट इति शब्दः कृष्ट इति शब्दात् पच इति धातु तदनन्तरं केप्पु प्रत्ययः तत्र किमपि नास्ति मिलित्वा तत्र विषय पच धातोः साक्षात् पच धातोः य भवति पच धातोः केप्पु प्रत्ययः य भवति चेत् कृष्टपच्य इति रूपं भवति कृष्टपच्य कृष्टपच्य इति प्रातिपदिकं भवति कृष्टपच्य इति प्रातिपदिकानन्तरं तत्र कृष्टपच्याः इति बहुवचनमस्ति कृष्टपच्याः बहुवचनमस्ति इति कृत्वा जस् प्रत्ययः जस् प्रत्ययस्य पुनः अन्य प्रक्रियाः भवन्ति तर्हि कृष्टपच्याः इति रूपं भवति कृष्टपच्याः इति रूपं भवति तत्र एवं स्पष्टमस्ति परन्तु शुद्धकर्मणि अत्र कर्मकर्तरि प्रयोगे अस्ति एवं शुद्धकर्मणि तत्र किम् उक्तं शुद्धे तु कर्मणि कृष्टपाक्याः इति प्रयोगः भवति शुद्धे तु कर्मणि इत्युक्ते किमस्ति शुद्धे तु कर्मणि इत्युक्ते शुद्धकर्म भवति यथा कर्मकर्तरि न भवति साक्षात् कर्म भवति चेत् तत्र केप्पु प्रत्ययः न भवति तत्र तु ऋलोर्ण्यत् इति सूत्रेण तत्र ण्यत् प्रत्ययः भवति तत्र कृष्ण इति अहं पुनः मुद्रणं न करोमि अत्र पच ततः ण्यत् भवति ण्यत् प्रत्ययः अस्तु नाम ण्यत् प्रत्ययः भवति चेदपि य एव भवति भवन्तः जानन्तु ण्य भवति तदनन्तरं ततः किं भवति तत्र ऋहलोर्ण्यत् इति ण्यत् भवति अतः उभतायाः इति सूत्रेण तत्र उभता वृद्धि भवति तर्हि पाच इति भवति पाच क्षम्यतां पाच सत्यं पाच इति भवति या भवति तदनन्तरं पुनः चचोः गुखिण्यतोः इति सूत्रेण पाक इति भवति पाक इति भवति या इति भवति पाक्य इति भवति रूपं भवति पाक्य इति भवति पाक्य इति प्रातिपदिकं तस्मात् सुप्रत्ययः तर्हि सुप्रत्यये अनन्तरं तत्र पाक्य बहुवचनमस्ति खलु तर्हि जस् प्रत्ययः भवति बहुवचनमस्ति इति कृत्वा तत्र जस् प्रत्ययः भवति पाक्याः इति कृष्णपाक्याः इति रूपं भवति कृष्णपाक्याः इति रूपं भवति तत्र कृष्टे पाच्यन्ते इत्यर्थे कृष्णपाक्याः इति कृष्टे पाच्यन्ते इति कृष्णपाक्याः इति प्रयोगः भवति कृष्णपाक्याः इति तावदेव तत्र वक्तव्यमस्ति इतोपि एकः शब्दः अस्ति तस्मिन् सूत्रे तदस्ति न व्यथते इति अव्यथ्यः इति प्रयोगः न व्यथते इति अव्यथ्यः इति एतावत्पर्यन्तम् अस्माकं चर्चा समाप्ता इदानीम् अत्र अन्तिमवर्णः अन्तिमप्रयोगः अर्थसूत्रे अव्यथ्याः इति अव्यथ्याः
इति प्रयोगः तत्र न व्यथते इति अव्यथ्यः इति अस्ति तत्र एवमस्ति तत्र व्यथ धातु व्यथितः न भवति इत्यर्थे न व्यथते इत्यर्थे अव्यथ्यः इति प्रयोगः तत्र मूलधातुः अस्ति व्यथ धातु अस्ति व्यथ धातु अस्ति व्यथ इति व्यथ भयसञ्चलनयोः इति मूलधातु भवन्तः शब्दं तु श्रुतवन्तः स्युः तत्र व्यथते व्यथेते व्यथन्ते इति अस्ति मूलधातु व्यथ व्यथ इति अस्ति अनुदात्तङित् अस्ति अनुदात्तङित् अस्ति इति कृत्वा आत्मनेपदी प्रयोगः अत्र पश्यतु व्यथ इति अनुदात्तङित् अस्ति तत्र अनुदात्तङित् अस्ति भयसञ्चालनयोः इत्यर्थे व्यथते व्यथेते व्यथन्ते इति सिद्धरूपं भवति तत्र किञ्चित् एवं पश्यतु तत्र किरातार्जुने तवाभिधानाद् व्यथते नताननः इति प्रयोगः तत्र विव्यथे इति प्रयोगः अस्ति किरातार्जुनी एव न विव्यथे तस्य मनो न हि प्रियम् इति प्रयोगः यत् सर्वं व्यथते इत्यादि काव्येषु दृश्यते तस्य व्यथा इति इत्यादि शब्दाः भवन्ति ततः अस्तु नाम पर्याप्तं तर्हि तत्र कः धातुः व्यथ धातुः व्यथ इति धातु तदनन्तरं क्यप्पु प्रत्ययः ततः पूर्वं तत्र किमस्ति न इति अस्ति खलु न इति अपि अस्ति न व्यथ य इति अस्ति न इत्यस्य तत्र किं भवति तत्र अव्यथ इति भवति अव्यथ इति भवति राइट किं किं भवति आ इति भवति व्यथ इति भवति न अव्यथ इति अव्यथ न भवति अव्यथ भवति न राइट अव्यथ न भवति राइट अव्यथ या अव्यथ्य इति भवति अव्यथ्य इति भवति अव्यथ्य इति भवति तत्र प्रथम एकवचने अव्यथ्यः इति रूपं भवति अव्यथ्यः इत्युक्ते न व्यथितः भवति इत्यर्थे न व्यथितः इति भवति इत्यर्थे अव्यथ्यः इति शब्दः अव्यथ्यः इति सुप्रत्यये ऋत्वे विसर्गे अव्यथ्यः इति प्रयोगः भवति इदानीं तस्मिन् विषये मया अधिकं वक्तव्यं नास्ति अर्थः जानन्ति अर्थः इदानीम् एतावत्पर्यन्तम् इदानीम् एतस्य सूत्रस्य पूर्णविवरणं समाप्तम् अस्माकं किञ्चित् दीर्घं सूत्रम् आसीत् तत्र किं सूत्रमस्ति एवम् इदं सूत्रं समाप्तम् इदानीं वयम् अग्रिमसूत्रं प्रति गच्छामः इदानीम् अस्माकम् अग्रिमं सूत्रमस्ति तत्र 2866 अग्रिमं सूत्रं भिद्योध्यौ नदे इति अग्रिमं सूत्रमस्ति अग्रिमं सूत्रं एवम् उच्चारणमस्ति भिद्योध्यौ नदे इति तस्य उच्चारणं भवति तत्र एवमस्ति तत्र भिद्योध्यौ नदे इति अस्ति भिद्यश्च उद्ध्यश्च तयोः इति इतरेतरयोगद्वन्द्वः तत्र भिद्यश्च
उद्ध्यश्च तयोः इतरेतरयोगद्वन्द्वः भिद्योध्यतौ इति अस्ति। भिद्योध्यतौ इति प्रथम द्विवचनं भवति तत्र। भिद्य च उद्ध्य च भिद्योद्यौ। नदे इति अस्ति। नदम् नदम् इति शब्दः। नदम् इति शब्दः तत्र नदम् इति शब्दस्य सप्तमी एकवचनं। नदम् इत्युक्ते नदी विशेषः किञ्चित् बृहदाकारः। बृहदाकारा नदी नदम् इत्युच्यते। बृहदाकारा नदी नदम् इत्युच्यते। नदं नाम बृहदाकारा नदी इति अस्ति। अधिक बृहत् आकारः महती भवति तस्य इति नदे इति। तर्हि एवं शब्दद्वयमस्ति। केप् विधायकं केप् अनुवर्तते। केप् पूर्वसूत्र यदा पूर्वं तद् वयं जानीमः ततः वतस्सुपि केप् च इति सूत्रात् केप् इति अनुवर्तते। अनन्तरं कृत् अस्ति एव कृतति इति वयं जानीमः। प्रत्ययः परश्च आद्युदात्तश्च कृत्याः धातोः इति सर्वविध तत्र अधिकाराः भवन्ति। तर्हि केप् निपात्यते। निपातनं सूत्रं। निपातनसूत्रमिदं सूत्रं निपातनं करोति। विधिसूत्रं नास्ति। निपातयति। किं निपातयति? केप् निपातयति। केप् प्रत्ययः निपात्यते अनेन सूत्रेण। भिदेः उच्छेश्च। भिद धातु तदनन्तरम् उच्छ धातु। भिद धातु तदनन्तरम् उच्छ धातु। एताभ्यां धातुभ्यां केप् निपात्यते। कस्मिन् अर्थे कस्मिन् सन्दर्भे? नदे अभिधेये। यत्र अभिधेयः अभिधेयः नद इति शब्दः भवति। तत्र नद इति अभिधेये नद इति विशेषं भवति। नद नद विषये वक्तव्यं भवति। नद इत्यभिधेये किं भवति? भितेः उच्छेश्च केप् स्यात् इति। तत्र काशिकायां पश्यतु। काशिकार्थः इतोपि किञ्चित् दीर्घः। भितेः उच्छेश्च केप् निपात्यते नदे अभिधेये च। मनोरमायां एतावत् दत्तमस्ति। अत्र भितेः उच्छेश्च केप्। तेन सह किम् अपि विधीयते? उच्छेः धत्वं च। उच्छेः धत्वं च। तत्र च उच्छेः इति शब्दे तत्र धकारः आदेशः भवति इत्यपि अस्ति। उच्छेः धत्वं च। तर्हि झकारस्य तत्र तत्र वयं पश्यामः। यदा वयं प्रक्रियां पश्यामः तत् पश्यामः। तत्र धत्वमपि विधीयते। तर्हि अस्मिन् सूत्रे विवरणं स्पष्टं। तत्र बालमनोरमा तत्र किमपि तथा नास्ति। भिद्योद्यौ नदे इति दत्तमस्ति। अर्थात् भिदेः उच्छेश्च केप्। मनोरमा अपेक्षया अहं पश्यामि काशिकार्थः इतोपि सरलः स्पष्टः च। अन्यत्र किञ्चित् अल्पमेव अस्ति। एतद् योग्यम्। एतत् अस्तु। तत्र अन्यत् किमपि तत्र वक्तव्यं तथा नास्ति। वयं साक्षात् उदाहरणं प्रति गच्छामः। तत्र धातु अस्ति अस्माकं हस्ते। मूलधातु अस्ति। अत्र भिद इति धातु अस्ति। भिद धातु अस्ति। भिद धातु राइट। भिद धातोः अर्थः कः? भिद मूलधातु एवमस्ति। मूलधातु अस्ति भिदिर इति धातु। उभयपदी अस्ति। स्वरित इत् अस्ति धातु। स्वरित इत् धातु अस्ति। भीदीर विदारणे इति धातु। भीदीर विदारणे इति। भिनत्ति भिन्तः अथवा भित्तः भिन्तन्ति इति रूपं भवति। भिनत्सि भिन्थः भिन्थः। तत्र एकः तकारः अधिकः भवति। तत्र भिन्थ भिन्थ। भिनत्मि भिन्थः भिन्त्वः भिन्त्मः इति सिद्धरूपं भवति परस्मैपदी। आत्मनेपदी भिन्ते भिन्तादे भिन्तन्ते इत्यपि रूपं भवति। तत्र भवन्तः द्रष्टुं शक्नुवन्ति। भीदिर विदारणे इति अस्ति। भीदिर विद धादिगण पठित धातुः उभयपदी। सकर्मक धातु अनिट् अस्ति। अनिट् अस्ति। प्रयोगाः अपि भवन्ति। पश्यतु बहुशः तत्र प्रयोगाः सन्ति। ततो बिभेद पौलस्त्यः इति
रघुवंशस्य द्वित्रि उदाहरणानि तत्र दत्तानि सन्ति। यदा भेत्स्यत्यज कुम्भमयो मुखेन इति। अस्तु, तर्हि भिद धातु, भिद धातोः क्यप्पु प्रत्ययः। भिद धातु तत्र किं भवति इति पश्यामः। एवं किमपि नास्ति तत्र विशेषतया, तत्रापि एवं यत्र सूत्राणि बहु सरलानि, यत्र उदाहरणं भिद धातु भिनत्ति कूलम् इति अर्थे, भिनत्ति कूलम् इत्यर्थे पश्यतु अत्र भिनत्ति कूलम्, भिनत्ति कूलम् इत्युक्ते कः अर्थः? यदा तटप्रदेशान् विदारयति इत्यर्थः। यदा तटम् उल्लङ्घ्य नदं गच्छति इति भिनत्ति कूलम्, कूलमिति तटप्रदेशः, कूलमिति तटप्रदेशः। भिनत्ति कूलम् इत्यर्थे भिद्यः इति, भिद्यः नदः, भिद्यः नदः इत्युक्ते सः नदः कूलं भिनत्ति इत्यर्थः। कूलं भिनत्ति अर्थात् तटस्य तटप्रदेशं विदारयति इत्यर्थः इति तत्र एवं प्रयोगः भवति। भिनत्ति कूलम् इति भिद्यः इति अस्ति। भिद या भिद्य, तस्मात् सुप्रत्यये रुत्वे विसर्गे भिनत्ति इति भिद्यः इति रूपं भवति। रैट्, भिद या भिद्य, भिदिर विदारणे इति धातुः अस्ति। नदशब्दः पुल्लिङ्गशब्दः, नदशब्दः पुल्लिङ्गशब्दः नदः इति भवति। यदि लघु नदी अस्ति चेत् स्त्रीलिङ्गशब्दः नदी इति भवति। परन्तु बृहत् अस्ति, बृहदाकारः भवति चेत् नदी न भवति, नदः भवति। नदः भवति चेत् पुल्लिङ्गे प्रयोगः भवति, नदः इति। तदनन्तरम् अग्रिमं रूपमस्ति तत्र, अग्रिमं रूपं पश्यामः। उच्छति उदकम् इति उद्ध्यः इति प्रयोगः। उच्छति, उच्छति तत्र मूलधातु किम् आसीत्? उच्छ धातु अस्ति न, धातुं पश्यामः एकवारं। मूलधातु अस्ति उच्छ, उ अनन्तरं ज अनन्तरं छ इति धातुः अस्ति। उच्छ इति धातुः भवति, पश्यतु। उच्छ धातु, उच्छ उत्सर्गे इति अस्ति, परस्मैपदधातुः अस्ति। उच्छ उत्सर्गे इति, तत्र उत्सर्गे टु अबैंडन, टु लीव इत्यर्थे उत्सर्गः इत्यर्थे उच्छ उत्सर्गे इति। तत्र एवमस्ति, यदा यदा जलं बहिः प्रक्षिपति अत्र तस्मिन् अर्थे उच्छति इति प्रयोगः। यदा फौण्डन् इत्यादिकं भवति खलु, फौण्डन्स् इत्यादिकं भवति, यदा तत्र एवं भवति खलु, तद् उच्छति जलं, तद् उच्छति जलं, जलम् उत्सर्गं, जलस्य उत्सर्गः भवति तत्र। उच्छति, उच्छतः, उच्छन्ति, उच्छसि, उच्छतः, उच्छत, उच्छामि, उच्छावः, उच्छामः इति प्रयोगः तुदादिगणे अस्ति। परस्मैपदधातु, सकर्मकधातु। तत्र पश्यामः, तर्हि तत्र एवमस्ति, तत्र मूलधातुः अस्ति उच्छ इति धातुः अस्ति। तत्र मूलतः दकारः अस्ति तस्मिन् इति उच्यते, तदनन्तरं तत्र कुत्वं भूत्वा उच्छ इति भवति इति तत्र अस्ति। तर्हि अत्र पश्यामः किं भवति? धकारादेशः भवति। कस्य स्थाने? झकारस्य स्थाने धकारादेशः भवति। तदनन्तरं पुनः नैमित्तिकजकारस्य स्थानेपि धकारादेशः भवति। तर्हि किं भवति इति पश्यामः। किं धातु, कः धातुः अस्ति? उ ज उच्च धातु, उच्च धातोः क्यप्पु प्रत्ययः, उच्च धातोः क्यप्पु प्रत्ययः भवति। तर्हि उ अनन्तरं ज अनन्तरं यदा अत्र अनेन सूत्रेण निपात्यते, किं निपात्यते? झकारस्य स्थाने धकारः निपात्यते। तर्हि किं भवति? एवं भवति, उजध इति भवति। अत्र निमित्तमस्ति झ जकारस्य, अत्र निमित्तमस्ति झकारः। वस्तुतः तदेव अहं पूर्वम् उक्तवान् आसम्,
तत्र मूलतः एष धातुः किमस्ति? उ द अनन्तरं किमस्ति? मूलधातुः अस्ति उ द एवमस्ति, मूलधातु एवमस्ति, परन्तु एतत् निमित्तमस्ति झ। एतेन निमित्तेन अत्र किं जातमस्ति? एतस्य दकारस्य स्थाने तत्र जकारः आगतः अस्ति, येन उच्छ इति अस्ति। तेन कारणेन अत्र किं भवति? झकारः अत्र दकारस्य निमित्तमस्ति। झकारः अत्र अस्ति खलु, तद् वस्तुतः अत्रत्य झकारः एतस्य जकारस्य निमित्तमस्ति। किं भवति? निमित्तापाये नैमित्तिकस्यापि अपायः इति अस्ति। निमित्तं यदि गच्छति तर्हि नैमित्तिकमपि गच्छति। तेन कारणेन किं भवति? अत्र उ इति भवति, तदनन्तरं जकारस्य स्थाने इदानीं किं भवति? दकारः भवति, तदनन्तरं पुनः धकारः भवति। एवम् उद्ध इति भवति। तत्र उद्ध इति भवति। तदनन्तरं पुनः अस्माकं यप्रत्ययः भवति। तर्हि उद ध य इति भवति। उद ध य इति भवति चेत् उद अनन्तरं ध य इति प्रातिपदिकं भवति। उद्ध्य इति प्रातिपदिकं भवति। उद्ध्य इति प्रातिपदिकं भवति। उद्ध्य इति उद्ध्य इति प्रातिपदिकं भवति। तत्र उद्ध्यः इति पुल्लिङ्गे नदः इत्यस्य विशेषणमस्ति। नदः इत्यस्य विशेषणमस्ति इति कृत्वा तत्र प्रातिपदिकसंज्ञा सुप्रत्ययः ऋत्वे विसर्गे, सुप्रत्यये ऋत्वे विसर्गे उद्ध्यः इति रूपं भवति। उद्ध्यः इति रूपं भवति। राइट? तर्हि इदानीं नवीन धातुः अस्माभिः दृष्टः, तस्य एव प्रयोगः भवति। उद्ध्यः उद्ध्यः किं भवति? उद्ध्यः नदः। उद्ध्यः नदः इत्युक्ते किमस्ति? जलमेवं बहिः प्रसारयति, एवं प्रसारयति, उत्सर्गं करोति इति अर्थे उद्ध्यः नदः इति तत्र प्रयोगः भवति। उद्ध्यः नदः। इदानीं वयम् अग्रे गच्छामः। तत्र अग्रिमं सूत्रमस्ति। इदं सूत्रं समाप्तं। तत्र एकं वाक्यमस्ति, नदे इति किमर्थम् इति उक्तं। नदे इति किमर्थम् इति। यत् नदी अर्थे, नदे अर्थे एव तत्र केप्पु प्रत्ययः भवति। अन्यथा तु तत्र पश्यतु, तृच्छु प्रत्ययः भवति। भेता अनन्तरम् उच्छिता इति एवं रूपाणि भवन्ति। तृच्छु प्रत्ययान्तः शब्दः, तत्र तृच्छु प्रत्ययः भवति चेत् इटागमः अपि भवति। तर्हि उच्छिता इति रूपं भवति एकत्र, अन्यत्र तु भेता इति रूपं भवति। एतत्र केप्पु प्रत्ययः न भवति। तृच्छु प्रत्ययान्तस्य रूपाणां परिचयः अग्रे भवति पूर्वकृतन्तप्रकरणे, तत्र तस्य प्रक्रियां दर्शयामि। तेन कारणेन इदानीम् एतस्य प्रक्रिया निमित्तम् अहं न गच्छामि। यदा ण्वल्तृचौ इति सूत्रम् अहं प्रतिपादयामि तर्हि एतत् सर्वं तत्र आयाति, तत्र अहं प्रतिपादयामि। अग्रिमं सूत्रं पुष्यसिद्ध्यौ नक्षत्रे इति अग्रिमं सूत्रमस्ति। पुष्यसिद्ध्यौ नक्षत्रे इति अस्ति। पुष्यसिद्ध्यौ इति तत्र एवमस्ति शब्दद्वयं तत्र 6-7 पुष्यश्च सिद्ध्यश्च, पुष्यश्च सिद्ध्यश्च, पुष्यसिद्ध्यौ इति प्रथमा द्विवचनम्। इतरेतरयोगद्वन्द्वः। पुष्यश्च सिद्ध्यश्च पुष्यसिद्ध्यौ इति तत्र भवति। नक्षत्रे इति तत्र सप्तमी एकवचनं। नक्षत्रे इति केप् अनुवर्तते। निपातनमस्ति अत्रापि। पुष्य अनन्तरं सिद्ध्य इति शब्दद्वयं निपात्यते। तत्र केप् इति अनुवर्ति, अनन्तरं कृत् इति अनुवर्तते। प्रत्ययः परश्च आद्युदात्तः च कृत्याः धातोः इत्यादि यथा पूर्वम् अतिकाराः भवन्ति। पुष धातु
सिध धातु इति धातुद्वयं पुषेः सिधेश्च अधिकरणे अर्थे क्यप् निपात्यते नक्षत्रे अभिधेये यत्र नक्षत्रवाचक शब्दः भवति यदा पुष्य नक्षत्रम् इति अस्ति खलु पुष्य नक्षत्रं तस्यैव पर्यायः अस्ति सिद्ध नक्षत्रम् इति तत्र पुष्य अनन्तरं सिद्ध्य इति एते सर्वे नक्षत्रवाचिनः शब्दाः तर्हि पुष धातु सिध धातु एतेभ्यः अधिकरणे अर्थे किं भवति क्यप् निपात्यते पुष्यन्ति अस्मिन् अर्थाः इति पुष्यः पुष्यन्ति अस्मिन् अर्थाः इति तत्र पश्यतु अधिकरणे क्यप् निपात्यते पुष्यन्ति अस्मिन् अर्थे अर्थाः इति तत्र पुष्यन्ति अस्मिन् अर्थाः इति पुष्यः पुष्यः इति अस्ति अर्थात् यदा सभी सर्वपदार्थानपि तत्र एवं तत्र किं वदामः तद् उत्पन्नं भवति यदा सर्वपदार्थाः अपि यथेष्टं भवति इत्यर्थे पुष्यति पुष्पोषणे पुष्पुष्टौ इति धातु अस्ति पुष्पुष्टौ सर्वेषामपि पदार्थानां पुष्टिः भवति अस्मिन् इति पुष्यनक्षत्रे यदा पुष्यनक्षत्रे यत्किमपि भवति आरम्भं करोति अथवा जन्म तद् अनन्तरस्य पुष्टि अधिकं भवति इत्यर्थे पुष्यन्ति अस्मिन् अर्थाः पदार्थाः इति पुष्यः इति प्रयोगः तस्मिन्नेव अर्थे सिद्ध्यन्ति अस्मिन् इति सिद्ध्यः इत्यपि अस्ति सिद्ध्यन्ति अस्मिन् इति सिद्ध्यः इत्यपि अस्ति रूपद्वयं तत्र सरलं सूत्रं सरलम् अत्यन्तं सरलं केवलं निपातनमस्ति तत्र पुष धातोः पुष्य इति शब्दः सिद्ध धातोः सिद्धे इति शब्दः कस्मिन् अर्थे नक्षत्रवाचके अर्थे नक्षत्रार्थे तत्र अधिकरणे अर्थे नक्षत्रवाचके अधिकरणे अर्थे अर्थात् पुष्यन्ति अस्मिन् अर्थाः इति पुष्यः अनन्तरं सिद्ध्यन्ति अस्मिन् अर्थाः इति तत्र सिद्ध्यः इति प्रयोगः भवति धातु अस्ति पुष धातु तत्र पुष इति धातु भवति पश्यामः धातु पुष पुष्टौ इति धातु परस्मैपदी भुवादिगणपठित धातुः पुष पुष्टौ इति अस्ति पुष्टि अर्थे टू नरिश टू ब्रिंग अप टू सपोर्ट इत्यादि अर्थे पोषति पोषतः पोषन्ति पोषसि पोषतः पोषतः पोषामि पोषावः पोषामः इति सिद्धरूपं भवति पश्यतु पुपोष वृद्धिं हरिदश्वदीधतेः पुपोष गांभीर्य मनोहरं वपुः इत्यादि प्रयोगाः पुपोष इति तस्य लिट्लकार रूपमस्ति उत्कर्षं पुपुषो उत्कर्षं पुपुषोर्गुणाः इति पुष्य पुष पुष धातोः किं भवति पुष धातोः य क्यप् प्रत्ययः पुष धातोः क्यप् इति प्रत्ययः पु ष इति धातु पुष धातु य प्रत्ययः बस पुष्य इति भवति पुष्यः इति भवति पुष धातु तस्मात् पुष धातोः य प्रत्ययः इति भवति पुष्य इति प्रातिपदिकं तस्मात् सुप्रत्ययः तदनन्तरं विसर्गः पुष्यः इति रूपं भवति पुष्यः पुष्यः इति नक्षत्रवाची शब्दः राइट अग्रिम धातु अस्ति सिद्ध धातु अस्ति कः धातुः सिद्ध धातु अस्ति सिद्ध धातु किमर्थे कस्मिन् अर्थे अस्ति अत्र शीत सिद्ध इति यत्र यत्र भवति तत् सर्वं शीतु एकनिमेषः अत्र यस्मात् धातोः अस्ति तत्
सम्राद्धौ इति तत्र एतस्मिन् अर्थे शिथ सम्राद्धौ इति धातुः अस्ति अत्र सिद्ध्यति सिद्ध्यतः सिद्ध्यन्ति इति रूपं भवति सिद्ध्यसि सिद्ध्यतः सिद्ध्यथ इति सिद्ध्यामि सिद्ध्यावः सिद्ध्यामः इति दिवादिगण परस्मैपदधातु शिधु सम्राद्धौ इति अस्ति यदा सिद्ध्यति इति अर्थे तत्र टू बी accomplished टू बी अचीव्ड टू बी रेडी इत्यादिषु अर्थेषु सिथ धातोः प्रयोगः भवति शिथु सम्राद्धौ इति धातुपाठे तस्मात् धातोः एतद् अत्र शिथु धातुः अस्ति केप्पु प्रत्ययः सिथ धातु केप्पु प्रत्ययः केप्पु प्रत्यये सति तत्र किं भवति तत्र अत्र एक नियमः अस्ति सिथ अनन्तरं य इति भवति चेत् तत्र धकारस्य द्वित्वं भवति अनचिच इति सूत्रेण अनचिच इति सूत्रेण तत्र द्वित्वं भवति चेत् भवन्तः जानन्ति एतत् सूत्रम् इको यणचि इति सूत्रस्य अनन्तरं भवन्तः तत् पठितवन्तः तत्र सुधी उपास्य इत्यत्र शुद्ध्युपास्य इति रूपं दृष्टवन्तः तर्हि अत्र धकारस्य द्वित्वं भवति सि ध ध अनन्तरं य इति भवति अनन्तरं पुनः झलां जश्चषि सूत्रद्वयम् अस्ति अनन्तरं पश्यन्तु सूत्रद्वयम् अस्ति प्रथमं सूत्रम् अहम् उक्तवान् तत् किमस्ति सूत्रमस्ति अनचिच इति द्वित्वविधायकं सूत्रमस्ति अनचिच इति अच् वर्णात् परः यः यर् वर्णः तस्मात् अग्रे अच् वर्णः नास्ति चेत् तस्य यर् वर्णस्य विकल्पेन द्वित्वं भवति इति सूत्रम् एकवारं स्मरतु अनचिच इति तदनन्तरं पुनः अग्रिमं सूत्रमस्ति एवम् एतदपि सूत्रमस्ति झलां जश्चषि इति सूत्रमस्ति झलां जस् झषि इति सूत्रमस्ति एतत् झल् वर्णस्य जस् परे जस् इति पश्यतु अत्र झल झल इत्युक्ते वर्गचतुर्थः वर्गतृतीयः एतस्मिन् विषये वयं चिन्ता न करणीया श्वः मम सन्धिवर्गे एतस्य विवरणं भवति एतस्मिन् विषये इदानीम् अहं विवरणं न करोमि सर्वं सन्धिविषयः यदा सन्धिवर्गेषु एतस्य अधिकविवरणं भवति प्रक्रिया तर्हि इदानीं सी झलां झस् झषि इति सूत्रेण किं भवति सी द ध य इति भवति सिद्ध य इति भवति तर्हि सी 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 द ध य सिद्ध्य इति भवति तस्मात् सुप्रत्ययः तर्हि सुप्रत्ययः सिद्ध्य एवं रूपं भवति सी द ध य विसर्गः सिद्ध्यः इति रूपं भवति सिद्ध्यः इति पुष्यपर्यायवाचकः शब्दः सिद्ध्यः इति पुष्यपर्यायः अस्ति यदा अधिकरणार्थे एवं रूपं भवति पुष्यः अनन्तरं सिद्ध्यः इति अधिकरणार्थे एवं रूपं भवति अधिकरणार्थे एवं रूपं भवति नक्षत्रवाचके द्योत्ये अन्यत्र अधिकरणार्थे अयं शब्दः न भवति अन्यत्र लुट् भवति तत्र लुट् भूत्वा अन्यत्र नक्षत्रार्थः नास्ति चेत् अधिकरणार्थे लुट् भूत्वा तत्र किं भवति पोषणम् एवं भवति पोषणम् इति रूपं भवति पोषणम् इति भवति यदा लुट् भवति करणार्थे लुट् भवति पोषणम् इति रूपं भवति यदि चिन्ता नास्ति लुट् सन्दर्भे एतस्मिन् विषये अन्यत् अत्रापि पश्यतु एवं सेधनम् इति रूपं भवति एवं रूपं भवति अन्यथा सेधनम् इति रूपं भवति पश्यतु एतत् सर्वं लुट् प्रत्ययान्तशब्दः लुट् प्रत्ययान्तः यदा नक्षत्रवाचकशब्दः नास्ति नक्षत्रार्थः अत्र नास्ति तर्हि पोषणं
अनन्तरं सेधनम् इति इत्यादि रूपाणि भवन्ति। तत् केवलं तत्र नास्ति, कौमुद्यां नास्ति, भवतां ज्ञानाय उक्तं। यदा वयं तत्र प्रकरणं पश्यामः तस्मिन् सन्दर्भे पश्यामः। तर्हि पुष्यसिद्ध्यौ नक्षत्रे इति अधिकरणे क्यप् निपात्यते। पुष्यन्ति अस्मिन् अर्थाः इति तत्र तत्र एवं रूपं भवति। अग्रे गच्छामः वयम्। इदानीम् एतत् सूत्रम् अत्र समाप्तं भवति। तत्र अग्रिमं सूत्रमस्ति, किमस्ति? विपूय विनीय जित्या मुञ्ज कल्कहलिषु इति अग्रिमं सूत्रम्। किमस्ति? विपूय विनीय जित्या मुञ्ज कल्कहलिषु इति अस्माकम् अग्रिमं सूत्रम्। सूत्रमस्ति तत्र एवमस्ति 28 किमस्ति 68। पश्यतु तत्र के शब्दाः सन्ति? विपूय विनीय जित्याः इति मिलित्वा प्रथमा बहुवचन विपूय विनीय जित्याः इति। विपूयश्च विनीयश्च जित्यश्च इति तेषाम् इतरेतर योगद्वन्द्वः विपूय विनीय जित्याः इति प्रथमा बहुवचनान्त शब्दः। तदनन्तरं पुनः द्वितीयः शब्दः अस्ति तत्र मुञ्ज कल्क हलिषु इति द्वितीयः शब्दः। तत्रापि मुञ्जश्च कल्कश्च हलिश्च, मुञ्जश्च कल्कश्च हलिश्च, एतेषु अर्थेषु मुञ्ज कल्क हलि इति एतेषु अर्थेषु निपूय विनीय जित्य इति शब्दाः निपात्यन्ते। सूत्रार्थः स्पष्टः। किमस्ति? पश्यतु अत्र निपूय विनीय जित्य इत्येते शब्दाः निपात्यन्ते यथासंख्यं कस्मिन् अर्थे? मुञ्ज कल्क हलि इत्येतेषु अर्थेषु बोध्येषु इति अस्ति। अर्थात् मुञ्ज कल्क अनन्तरं किमस्ति? मुञ्ज कल्क अनन्तरं हलि, एतेषु अर्थेषु के शब्दाः निपात्यन्ते? मुञ्ज इत्यर्थे निपूय, कल्क इत्यर्थे विनीय, हलि इत्यर्थे जित्य इति एते शब्दाः अत्र निपात्यन्ते। तत्र पश्यामः, चिन्ता न करणीयं। तत्र मुञ्ज इत्युक्ते मुञ्ज इति तृणविशेषः, मुञ्ज इति तृणविशेषः। यदा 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 रज्जु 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 इत्यादिकं निर्माणाय यः तृणविशेषः भवति तस्य संशोधनं तदर्थं योग्यम्। अर्थात् रज्जु इत्यादि निर्माणाय अन्वेष्टुं योग्यं किमस्ति? रज्जु तृणविशेषः विपूयः इत्युच्यते। विपूयः इति तत्र तत्र रज्जु तृणविशेष तेन कारणेन स्यात् कदाचित् यदा मौञ्ज इति शब्दः अपि ततः निष्पन्नः भवति। तत्र विपूय इति शब्दः तत्र पून्य धातुः अस्ति। एकं रूपम् इतः दृष्ट्वा वयम् अत्र अनन्तरं पून्यपवने इति धातुः अस्ति। मूलधातुः अस्ति पू इति अस्ति। पून्यपवने धातु पठ्यते। पश्यतु, पून्यपवने इति धातुः अस्ति। पून्यपवने पवते पवेते पवन्ते इति अस्ति। पून्यपवते इति इतोपि पूधातुः अस्ति। अत्र पूङ्पवने अस्ति। इदानीं वयं पश्यामः अपरापि धातुः अस्ति पून्यपवने इत्यपि अस्ति। पश्यतु, एतत् पुनाति इति भवति। पून्यपवने इति अस्माकं विषयः अत्र अस्ति। पुनाति पुनीतः पुनन्ति इति क्रियादिगणे भवति पून्यपवने।
पूज्यपवने इति धातोः तत्र किं भवति विपूय विनीय जित्या इति मुञ्ज इत्यर्थे मुञ्ज इत्यर्थे किं भवति मुञ्ज इत्यर्थे मुञ्ज इति तृणविशेषः तत्र तस्मिन् अर्थे विपूय इति शब्दः भवति वि तत्र केप् प्रत्ययः पूय प्रक्रिया पश्यतु वि इति उपसर्गः तदनन्तरं पू इति पूज्यपवने पू इति धातु केप् प्रत्ययः तत्र किं भवति विपूय इति भवति विपूयः इति तस्मात् विपूयः मुञ्जः मुञ्जः इति तृणविशेषः तत्र रज्ज्वादि कर्तुम् अयोग्यं तृणविशेषः इति तत् योग्यम् इत्यर्थे विपूयः मुञ्जः इति प्रयोगः भवति विपूयः सुप्रत्ययरुत्वे विसर्गे विपूयः इति प्रयोगः भवति इतोपि तत्र अन्य विषयाः अपि वक्तव्याः सन्ति इति कृत्वा इदं सूत्रम् अहं मध्ये अत्र स्थगयामि अनन्तरम् अग्रिमे दिवसे वर्गे वयं पुनः एतस्य अग्रिम उत्तरार्धं वयं पश्यामः शान्तिमन्त्रेण वर्गस्य अस्य समाप्तिं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।